చెప్పు నేను ఇంట్రొడక్షన్ చెప్పు. My name is Mautika, representing from grade 3 Begonia. My father name is Kishore. My mother name is Mautika. My sister name is Pregnika. యువర్ మదర్ నేమ్ ఇస్ మౌక్తికనా? Madhavi. మాధవి, యా. ఓకే, స్టార్ట్ చేద్దామా? రైట్. धृष्टकेतुश्चेकितानः दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुरित्कुन्तिभोजश्च सेव्यश्च नलपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौषश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्धं तान् प्रभीमिते पाञ्चजन्यं हृषीकेशः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्ट्वेमं स्वजनं काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्ट्वद्युम्नो विराटश्च सात्विकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दध्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो विनुनादयन् योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रा पश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सिखींस्तथा स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षये कृतं दोषं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वाष्णेय जायते वर्णसङ्करः सङ्करो नरकाय एव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैर्देतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अहो बत महत्पातुं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपालयः 14th स्टार्ट చేయి. अथ चतुर्दशोऽध्यायः गुणत्रय विभागयोगः अर्जुन उवाच अर्जुन उवाच न 14th अध्यायम् श्रीभगवानुवाच परं भूय
प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम धर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यतन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेयः मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजः प्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चान अप्रकाशो प्रवृत्तिश्च अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते तथा दीर्घम् तत्सि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् उदासीनवदासीनः गुणैर्यो न विचार्यते गुणैर्वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोः तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतस्य उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणा समतीत्रैतान् ब्रह्मभूयाय कल्पते ब्राह्मणो हि प्रतिष्ठाहम् अमृतास्याव्यवस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम सप्तदशोऽध्यायः चतुर्दशोऽध्यायः सरे यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रेषितं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिर्ज्ञेतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं अदेशकाले यद्दानम् अपात्रेभ्यश्च जीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमिद्युता हृद्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः
भक्ताः सततं ब्रह्मवादिनां सतित्यनपि सन्दायः फलं यज्ञतपक्रियाः ध्यानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षि काङ्क्षिभिः सद्भावे साधुभावे च सतित्ये तत्परयुज्यते प्रशस्त्रे कर्मणि तथा सद्यः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिस्थितिः चोच्यते कर्म चैव तद्ध्रियं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तत्त्रिविधं तपस्तत्कृतं च यत् स्व असदित्युच्यते पार्थ न च तत्प्रयत्नो ह्य ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सिद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः బాగుంది అన్న మెమరీ బాగుంది ఫస్ట్ చాప్టర్ లో దృష్టద్యుమ్నో అది దృష్ట్వద్యుమ్నో అన్నావు దృష్టద్యుమ్నో వకారం లేదు దృష్ట్వ తప్పు ఆ పేరే అతని పేరే దృష్టద్యుమ్నుడు సో నువ్వు వకారం యాడ్ చేయకూడదు సరేనా కరెక్ట్ గానే చెప్పాలి తర్వాత యుయుత్సుమ్ 28th శ్లోకాలో దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం యుయుత్సం అన్నావు సో అక్కడ ఉకారం ఒకటి మిస్ అయింది కృత్స్నం కరెక్ట్ గా చెప్పు కృత్స్నం అది ప్రాక్టీస్ చేయి సరేనా ఇప్పుడు నువ్వు ఎలా చెప్పావో నీకు శ్లోకం ఫ్లోలో కూడా అలాగే రావాలి నువ్వు ఆ తా వదిలేయకూడదు సరేనా కృత్ సం అట్లా ప్రాక్టీస్ చేయి కృత్స్నం తా హాఫ్ చెప్పాలి సా హాఫ్ చెప్పాలి నా ఫుల్ చెప్పాలి కృత్స్నం ఓకే అది ప్రాక్టీస్ చేసుకో అలాగే 14th చాప్టర్ లో 4th శ్లోకాలో కౌంతేయ అన్నావు సర్వ యోనిషు కౌంతేయ కాదు సరేనా అది అక్కడ ఉన్నది ఎక్స్క్లమేటరీ మార్క్ సో అది నువ్వు విసర్గా అనుకుని పొరపాటు పడద్దు టీచర్ చెప్పింది సరిగ్గా వినండి ఓకే తర్వాత 25th శ్లోకాలో మానాపమానయోస్తుల్య అది ఒకసారి చెప్పమ్మా మానాపమానయోస్తుల్యః తుల్యో మిత్రాయ పక్షయోః సర్వారంభ పరిత్యాగి గుణాతీతః స ఉచ్యతే ఇప్పుడు బాగా చెప్పావు ఇందాక గుణాతీతస్య ఉచ్యతే అని చెప్పావు ఇప్పుడు సా బాగా చెప్పావు సా కింద యకారం లేదు ఇందాక తప్పు చెప్పావు ఇప్పుడు కరెక్ట్ గా చెప్పావు బ్రహ్మణో హి ప్రతిష్టాహం అది బ్రాహ్మణో హి ప్రతిష్టాహం కాదు నువ్వు బ్రాహ్మణో అన్నావు బ్రహ్మణో హి ప్రతిష్టాహం అదొకటి తర్వాత 28th శ్లోక లాస్ట్ శ్లోక శ్రద్ధయా పరయా అది చెప్పమ్మా శ్రద్ధయా పరయా తప్తం తపస్తత్త్రివిధం నరైః తపస్తప్తం కృతం చయత్ తపస్తప్తం కృతం చేత్ స్వాధ్యాయ అసదిత్యుచ్యతే అసదిత్యుచ్యతే పార్థ న చ తత్ప్రయత్నో ఇహ ఆ తపస్తప్తం కృతం చేయత్ నువ్వు దేంతో కన్ఫ్యూజ్ అవుతున్నావు శ్రద్ధయా పరయా తప్తం తపస్తత్రివిధం నరైహి దాంతో కన్ఫ్యూజ్ అవుతున్నట్టున్నావు చూసుకో కొంచెం అది 17th శ్లోక ఇది 28 రెండు ఒకసారి బాగా చదువు సరేనా బాగుంది ఈ మిస్టేక్స్ కరెక్షన్ చేసుకో ఓకే ఓకే నాన్న బాయ్